गणपतिं भावये आनन्दनर्तन गणपतिं भावये आनन्दनर्तन गणपतिं भावये सदानन्दनर्तन गणपतिं भावये परमानन्दनर्तन गणपतिं भावये मूलाधार मूलाधार ओंकार गजवदनं परमं मूलाधार मूलाधार ओंकार गजवदनं परमं परमानन्दनर्तन गणपतिं भावये सदानन्दनर्तन गणपतिं भावये परमानन्दनर्तन गणपतिं भावये मूलाधार मूलाधार ओंकार गजवदनं परमं मूलाधार मूलाधार ओंकार गजवदनं परमं परमानन्दनर्तन गणपतिं भावये आनन्दमुनीन्द्रगणनुत शिव शङ्करमानसविलीलमानम् आनन्दमुनीन्द्रगणनुत शिव शङ्करमानसविलीलमानम् आनन्दमुनीन्द्रगणनुत शिव शङ्करमानसविलीलमानम् आनन्दमुनीन्द्रगणनुत शिव शङ्करमानसविलीलमानम् तन्त्रीलय समन्वित गन्धर्व चरणपदामुलीयमानम् आनन्दमुनीन्द्रगणनुत शिव शङ्करमानसविलीलमानम् तन्त्रीलय समन्वित गन्धर्व चरणपदामुलीयमानम् आनन्दनर्तन गणपतिं भावये तद्धिजं तरित तिजं तरित जं तरित तकधिजं तरित तिजं तरित जं तरित तद्धिजं तरित तिजं तरित जं तरित तकधिजं तरित तिजं तरित जं तरित तद्धिजं तरितां तकधिजं तरितै तद्धिजं तरित कधिजं तरित कडकजन् तकधिकितदिकिणत तकतदिकिणत तदिकिणत दिकिणत किणत तकधिकितदिकिणत तकतदिकिणत तदिकिणत दिकिणत किणत तकधिकितदिकिणत तकतदिकिणत तदिकिणत दिकिणत किणत तां तदैते तेजदत्तां तां तदैते तेजदत्तां तां
తక్కిట జుడు తక్కిట కిట తక్కిట తగడదుం తక్క తక్కిట జుడు తక్కిట కిట తక్కిట కడగదుం తక్క తక్కిట జుడు తక్కిట కిట తక్కిట కడగదుం దుమ్ తక్కిట కడగదుం దుమ్ తక్కిట కడగదుం దుమ్ తక్కిట కడగదుం దుమ్ తక్కిట కడగదుం తగడదుం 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 Rambya
या देवी सर्वभूतेषु विष्णुमायेति संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु